चतुर्थः सर्गः रामाभिषेषणम्। श्रुत्वा हनुमतो वाक्यं यथा वदनपूर्वशः ततो ब्रवीन्महातेजा रामः सत्यपराक्रमः। यान्निवेदयसे लङ्कां पुरीं भीमस्य रक्षसः क्षिप्रमेनामथिष्यामि सत्यमेतद्ब्रवीमि ते। अस्मिन् मुहूर्ते सुग्रीव प्रयाणमभिरोचये युक्तो मुहूर्तो विजयः प्राप्तो मध्यं दिवाकरः। अस्मिन् मुहूर्ते विजये प्राप्ते मध्यं दिवाकरे सीतां हृत्वा तु मे यातु क्वासौ यास्यति यास्यतः। सीता श्रुत्वाभियानं मे आशा मे श्रुति जीविते जीवितान्ते मृतं स्पृष्ट्वा सीता विषमिवातुरः। उत्तराफल्गुनी ह्यद्य श्वस्तुहस्तेन योक्षिते अभिप्रयाम सुग्रीव सर्वानीकसमावृताः। निमित्तानि च धन्यानि यानि प्रादुर्भवन्ति च निहत्य रावणं सीतामानयिष्यामि जानकी। उपरिष्टाद्धिनयनं स्फुरमाणमिदं मम विजयं समनुप्राप्तं शंसतीव मनोरथं। ततो वानरराजेन लक्ष्मणेन च पूजितः उवाच रामो धर्मात्मा पुनरप्यर्थकोविदः। अग्रे यातु बलस्यास्य नीलो मार्गमवेक्षितं वृतः शतसहस्रेण वानराणां तरस्विनां फलमूलवता नीलाशीतकाननवारिणा। पाथा मधुमता चाशु सेनां सेनापतेनया दूषयेयुर्दुरात्मानः पथि मूलफलोदकं। राक्षसाः परिरक्षेथास्तेभ्यस्त्वं नित्यमुद्यतः निम्नेषु गिरिदुर्गेषु वनेषु च वनौकसः। अभिप्लुत्याभिपश्येयुः परेषां निहतं बलं यच्छ फल्गुबलं किञ्चित् ततत्रैवोपयुज्यताम्। एतद्धि कृत्यं घोरं नो विक्रमेण प्रयुध्यताम्। सागरोघनिभं भीममग्रानीकं महाबलाः कपिसिंहाः प्रकर्षन्तु शतशोऽथ सहस्रशः। गजश्च गिरिसङ्काशो गवयश्च महाबलः गवाक्षाश्चाग्रतो यान्तु वाहिन्या वानरषभाः। यातु वानरवाहिन्या वानरः प्लवतां वरः पालयन् दक्षिणां पार्श्वं वृषभो वानरषभः। गन्धहस्तीव दुर्धर्षस्तरस्वी गन्धमादनः यातु वानरवाहिन्याः सव्यं पार्श्वमधिष्ठितः। यास्यामि बलमध्येऽहं बलौघमभिहर्षयन् अधिरुह्य हनुमन्तमैरावतमिवेश्वरः। अङ्गदेनैष संयातु लक्ष्मणश्चान्तकोपमः सार्वभौमेन भूतेषो द्रविणाधिपतिर्यथा। जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः ऋक्षराजो महासत्त्वः कुक्षिं रक्षन्तु ते त्रयः। राघवस्य वच श्रुत्वा सुग्रीवो वाहिनीपतिः व्याधिदेशमहावीर्यान् वानरान् वानरषभः। ते वानरगणाः सर्वे समुत्पत्य युत्सवः गुहाभ्यश्चिकरेभ्यश्च आशु पुप्लुविरे तदा। ततो वानरराजेन लक्ष्मणेन च पूजितः जगाम रामो धर्मात्मा ससैन्यो दक्षिणां दिशं। शतैः शतसहस्रैश्च कोटिभिरयुतैरपि वारणाभैश्च हरिभिर्ययो परिवृतस्तदा। तं यान्तमनुयाति स्म महती हरिवाहिनी रिट्टाः प्रमुदिताः सर्वे सुग्रीवेणाभिपालिताः। आप्लवन्तः प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः क्वेलन्तो विनदन्तश्च जग्मुर्वै दक्षिणां दिशं। भक्षयन्तः सुगन्धीनि मधूनि च फलानि च उद्वहन्तो महावृक्षान् मञ्जरी पुञ्जधारिणः। अन्योन्यं सहसा दृप्ता निर्वहन्ति क्षिपन्ति च पततश्चोत्पतन्त्यन्ये पातयन्त्यपरे परान्। रावणो नो निहन्तव्यः सर्वे च रजनीचराः इति गर्जन्ति हरयो राघवस्य समीपतः। पुरस्तादृशभो वीरो नीलः कुमुद एव च पन्थानं शोधयन्ति स्म वानरैर्बहुभिर्वृताः। मध्ये तु राजा सुग्रीवो रामो लक्ष्मण एव च बलिभिर्बहुभिः शूरैर्वृताः शत्रुनिबर्हणैः। हरिशतबलिर्वीरः कोटिभिर्दशभिर्वृतः सर्वामेको ह्यवष्टभ्य ररक्ष हरिवाहिनीं। कोटिशतपरिवारः केसरीपनसो गजः अर्कश्चातिबलः पार्श्वम् एकं तस्याभिरक्षति। सुषेणो जाम्बवांश्चैव ऋक्षैश्च बहुभिर्वृतौ सुग्रीवं पुरतः कृत्वा जघनं सम्ररक्षतुः। तेषां सेनापतिर्वीरो नीलो वानरपुङ्गवः सम्पतन् प्लवतां श्रेष्ठस्तद्बलं पर्यपालयत्। दरीमुखः प्रजङ्घश्च रम्बोऽथ रभसः कपिः सर्वतश्च युर्वीरास्त्वरयन्तः प्लवङ्गमान्। एवं ते हर्षार्दूला गच्छन्तो बलदर्पिताः अपश्यंस्ते गिरिश्रेष्ठं सह्यन् द्रुमलतायुतं। सर्रांसि च सफुल्लानि ताटकानि महान्ति च रामस्य शासनं ज्ञात्वा भीमकोपस्य भीतवत्।
वर्जयन्नगराभ्याशांस्तथा जनपदानपि सागरोघनिबं भीमं तद्वानरबलं महत् निःससर्प महाघोषं भीमघोष इवार्णवः तस्य दाशरथेः पार्श्वे शूरास्ते कपिकुञ्जराः तूर्णमापुप्लुबुः सर्वे सदश्वा इव चोदिताः कपिभ्यामुह्यमानौ तौ शुशुभाते नरषभौ महद्भ्यामिव संसृष्टौ ग्रहाभ्यां चन्द्रभास्करौ ततो वानरराजेन लक्ष्मणेन च पूजितः जगाम रामो धर्मात्मा ससैन्यो दक्षिणां दिशं तमङ्गदगतो रामं लक्ष्मणः शुभया गिरा उवाच परिपूर्णार्थो वचनं प्रतिभानवान् हृतमवाप्य वैदेहीं क्षिप्रं हत्वा च रावणं समुद्धार्थः प्रबुद्धार्थमयोध्यां प्रति यास्यसि महान्ति च निमित्तानि दिव्यभूमौ च राघव शुभानि तव पश्यामि सर्वाण्येवार्थसिद्धये अनुवाति शुभो वायुः सेनां मृदुहितः सुखः पूर्णवल्गुस्वराश्चे मे प्रवदन्ति मृगद्विजाः प्रसन्नाश्च दिशः सर्वा विमलश्च दिवाकरः उशना च प्रसन्नार्चिरनुत्वां भार्गवो गतः ब्रह्मराशिर्विशुद्धश्च शुद्धाश्च परमर्षयः अर्चिष्मन्तः प्रकाशन्ते ध्रुवं सर्वे प्रदक्षिणम् त्रिशङ्कुर्विमलो भाति राजर्षिः स पुरोहितः पितामहः पुरोऽस्माकमिक्ष्वाकूणां महात्मनां विमले च प्रकाशे ते विशाखे निरुपद्रवे नक्षत्रवरमस्माकम् इक्ष्वाकूणां महात्मनां नैरृतानां च नक्षत्रमभिपीड्यते मूलो मूलवता स्पृष्टो धूप्यते धूमकेतुना सर्वं चैतद्विनाशाय राक्षसानामुपस्थितं काले कालगृहीतानां नक्षत्रं गृहपीडितं प्रसन्नाः सुरसाश्चापो वनानि फलवन्ति च प्रवान्त्यभ्यधिकं गन्धान् यतर्थकुसुमाद्रुमाः व्यूढानि कपिसैन्यानि प्रकाशन्तेऽधिकं प्रभो देवानामिव सैन्यानि सङ्ग्रामे तरकामये यवमार्य समीक्ष्यैतान् प्रीतो भवितुमर्हसि इति भ्रातरमाश्वास्य हरिट्टः सौमित्रिमब्रवीत् अथावत्यमहीं कृत्स्नां जगाममहीति च मोह ऋक्षवानरशार्दूलैर्नखदंष्ट्रायुधैर्वृता कराग्रैश्चरणाग्रैश्च वानरैरुत्थितं रजः भीममन्तर्दधे लोकं निवार्य सवितुः प्रभां सपर्वतवनाकाशां दक्षिणां हरिवाहिनी छादयन्ति ययो भीमाद्यामिवाम्बुदसन्ततिः उत्तरन्त्यां च सेनायां सततं बहुयोजनं नदीस्रोतांसि सर्वाणि नस्यं दुर्विपरीतदत् सरांसि विमलाम्भांसि द्रुमाकीर्णांश्च पर्वतान् समान् भूमिप्रदेशांश्च वनानि फलवन्ति च मध्येन च समन्ताच्च तिर्यक्चादश्च साविशत समावृत्य महीं कृत्स्नां जगाममहिति च मोह तैर्टमनसः सर्वे जग्मुर्मारुतरं हसः हरयो राघवस्यार्थे समारोपितविक्रमाः हर्षवीर्यबलोद्रेकान् दर्शयन्तः परस्परं यौवनोत्सेकजान्दर्पान् विविधांश्चक्रुरध्वनि तत्र केचिद्धृतं जग्मुर उत्पेतुश्च तथा परे केचित् किलकिलां चक्रुः वानरा वनगोचराः प्रास्फोटयंश्च पुच्छानि सन्निजघ्नुः पदान्यपि भुजान् विक्षिप्य शैलांश्च द्रुमानन्ये भुजम्भिरे आरोहन्तश्च शृङ्गाणि गिरीनां गिरिगोचराः महानादान् विमुञ्चन्ते क्वेलामन्ये प्रचक्रिरे ऊर्वेगैश्च मामृदुर्लता जालान्यनेकटः जृम्भमाणाश्च विक्रान्ता विचिक्रीडुः शिलाद्रुमैः शतैः शतसहस्रैश्च कोटिभिश्च सहस्रशः वानराणां सुघोराणां यूथैः परिवृतामही सा स्म याति दिवारात्रं महती हरिवाहिनी हृट्टा प्रमुदिता सेना सुग्रीवेणाभिरक्षिता वानरास्त्वरितं यान्ति सर्वे युद्धाभिनन्दिनः मुमोक्ष इषवः सीता मुहूर्तं क्वापि नासता ततः पादपसम्बाधं नानामृगसमायुतं साह्यपर्वतमासेदुः मलयं च महीधरं काननानि विचित्राणि नदीप्रस्रवणानि च पश्यन्नभिययौ रामः सह्यस्य मलयस्य च चम्पकांस्तिलकांश्चूतानशोकान् सिन्धुवारकान् करवीरांश्च तिनिशान् भञ्जन्ति स्म प्लवङ्गमाः अङ्कोलांश्च करञ्जांश्च प्लक्षन्यग्रोधतिन्दुकान् जम्बूकामलनानीपान् भञ्जन्ति स्म प्लवङ्गमाः प्रस्तरेषु च रम्येषु विविधाः काननद्रुमाः
वायुवेगप्रचलिताः पुष्पैरवकिरन्ति तान् मारुतः सुखसंस्पर्शो वातिचन्दनशीतलः षट्पदैरनुकूजद्भिर्वनेषु मधुगन्धिषु अधिकं शैलराजस्तु धातुभिः सुविभूषितः धातुभ्यः प्रसृतो रेणुर्वायुवेगविघट्टितः सुमहद्वानरानीकं छादयामास सर्वतः गिरिप्रस्थेषु रम्येषु सर्वतः सम्प्रपुष्पिताः केतक्यः सिन्धुवाराश्च वासन्त्यश्च मनोरमाः माधव्यो गन्धपूर्णाश्च कुन्दगुल्माश्च पुष्पिताः चिरिबल्वा मधुकाश्च वञ्जुळा वकुलास्तथा स्फूर्जिकास्तिलकाश्चैव नागवृक्षाश्च पुष्पिताः चूताः पाटलयश्चैव कोविदाराश्च पुष्पिताः मूचुलिन्दार्जुनाश्चैव शिंशपाः कूरजास्तथा दवाशाल्मलयश्चैव रक्ताः कुरबकास्तथा हिन्तालास्तिनिकाश्चैव चूर्णकानीपकास्तथा नीलाशोकाश्च वर्णा अङ्कोलाः पद्मकास्तथा प्लवमानैः प्लवङ्गैस्तु सर्वे पर्याकुलीकृताः व्याप्यस्तस्मिन् गिरौ शीताः फल्वलानि तथैव च चक्रवाकानुचरिताः कारण्डवनिषेविताः प्लवैः क्रौञ्चैश्च सङ्कीर्णावराः मृगसेविताः ऋक्षस्तरुक्षिभिः सिंहैः शार्दूलैश्च भयावहैः व्यालैश्च बहुभिर्भीमैः सेव्यमानः समन्ततः पद्मैः सौगन्धिकैः कुमुदैश्चोत्पलैस्तथा वारिजैर्विविधैः पुष्पैः रम्यास्तत्र जलाशयाः तस्य सानुषु कूजन्ति नानाद्विजगणास्तथा स्नात्वा पीत्वोदकान्यत्र जले क्रीडन्ति वानराः अन्योन्यं प्लावयन्ति स्म शैलमारुह्य वानराः फलान्यनुमृतगन्धीनि मूलानि कुसुमानि च बोभञ्जुर्वानरास्तत्र पादपानां मदोत्कटाः द्रोणमात्रप्रमाणानि लम्बमानानि वानराः ययुः पिबन्तो रट्टास्ते मधूनि मधुपिङ्गलाः पादपानवभञ्जन्तो विकर्षन्तस्तथालताः विधमन्तो गिरिवरान् प्रययुः प्लवकर्षवाः सवृक्षेभ्योऽन्ये तु कूपयो नर्दन्त्यो मधुदर्पिताः अन्ये वृक्षान् प्रपद्यन्ते प्रपतन्त्यपि चापरे बभूव वसुधातैस्तु सम्पूर्णा हरियूथपैः यथा कलमकेदारैः पक्वैरिव वसुन्धरा महेन्द्रमथ सम्प्राप्य रामो राजीवलोचनः अध्यारोहन् महाबाहुः शिखरं द्रुमभूषितं ततः शिखरमारुह्य रामो दशरथात्मजः कूर्ममीनसमाकीर्णमपश्यत् सलिलाकरम् ते सह्यं समतिक्रम्य मलयञ्च महागिरिम् आसेदुरानुपूर्व्येण समुद्रं भीमनिस्वनम् अवरुह्य जगामाशु वेलावनमनुत्तमं रामो रमयतां शेटः स सुग्रीवः स लक्ष्मणः अथ धौतोपलतलां तोयौखैः सह सोत्थितैः वेलामासाद्य विपुलां रामो वचनमब्रवीत् ये ते वयमनुप्राप्ताः सुग्रीववरुणालयम् इहेदानीं चिन्ता सा यानः पूर्वं समुत्थिताः आतः परमतीरोऽयं सागरः सरिताम्पतिः न चायमनुपायेन शक्यस्तरितुमर्णवः तदिहैव निवेशोऽस्तु मन्त्रः प्रस्तूयतामिति यथेदं वानरबलं परं पारमवाप्नुयात् इतीव स महाबाहुः सीताहरणकर्षितः रामः सागरमासाद्य वासमाज्ञापयत्तदा सर्वाः सेनान् निवेश्यन्तां वेलायां हरिपुङ्गव सम्प्राप्तो मन्त्रकालो नः सागरस्यास्य लङ्घने स्वां स्वां सेनां समुत्सृज्य मा च कश्चित् कुतो व्रजेत् गच्छन्तु वानराः शूराः ज्ञेयं छन्नं भयञ्चनः रामस्य वचनं श्रुत्वा सुग्रीवः सह लक्ष्मणः सेनां न्यवेशयत्तीरे सागरस्य द्रुमायते विरराजसमीपस्थं सागरस्य च तद्बलं मधुपाण्डुजलश्रीमान् द्वितीय इव सागरः वेलवानवमुपागम्य ततस्ते हरिपुङ्गवाः विनिविष्टाः परम्पारं काङ्क्षमाणा महोदधेः तेषां निविशमानानां सैन्यसन्नाहनिस्वनः अन्तर्धाय महानादमर्णवस्य प्रशुश्रुवे सा वानराणां ध्वजिनी सुग्रीवेणाभिपालिता त्रिधा निविष्टा महती रामस्यार्थपराभवत् सा महार्णवमासाद्य हृट्टा वानरवाहिनी वायुवेगसमाधूतं पश्यमाना महार्णवं दूरपारमसम्बाधं रक्षो गणनिषेवितं पश्यन्तो वरुणावासं विषेदुर्हरियूथपाः चण्डनकरग्रहं घोरं क्षपादौ दिवसक्षये हसन्तमिव घेनौघैर्नृत्यन्तमिव चोर्मिभिः चन्द्रोदयसमुद्धूतं प्रतिचन्द्रसमाकुलं पीनष्टीव तरङ्गाग्रैरर्णवः फेनचन्दनं तदादाय करैरिन्दुर्लिम्पन्तीव दिगङ्गनाः चण्डानिलमहाग्राहैः कीर्णं तिमिङ्गिलैः
दीप्तभोगैरिवाकीर्णं भुजङ्गैर्भुजगालयम् अवगाढं महासत्त्वैर्नानाशैलसमाकुलं सुदुर्गं दुर्गमार्गं तम् अगाधमसुरालयम् मकरैर्नागभोगैश्च विगाढा वातलोलिताः उत्पेतुश्च निपेतुश्च प्रवृद्धा जलराशयः अग्निचूर्णमिवाविद्धं भस्वराम्बो महोरगं सारारिविषयं घोरं पातालविषयमं सदा सागरं चाम्बरप्रख्यमम्बरं सागरोपमं सागरं चाम्बरं चेति निर्विशेषमदृश्यत सम्पृक्तं नभसाप्यम्भः सम्पृक्तं च नभोऽम्भसा तादृग्रूपे स्म दृश्यते तारारत्नसमाकुले समुत्पतितमेघस्य वीचिमालाकुलस्य च विशेषो न द्वयोरासीत् सागरस्याम्बरस्य च अन्योन्यमहतासक्ता स्वसनुर्भीमनिस्वनाः ऊर्मयः सिन्धुराजस्य महाभैर्य इवाहवे रत्नौघजलसन्नादं विषक्तमिव वायुना उत्पतन्तमिव क्रुद्धं यादो गणसमाकुलम् ददृशुस्ते महोत्साह वाताहतमपां पतिम् अनिलोद्धतमाकाशे प्रवल्गन्तमिवोर्मिभिः ततो विस्मयमापन्ना ददृशुर्हर्यस्तदा भ्रान्तोर्मि जलसन्नादं प्रलोलमिव सागरम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे रामाभिषेचनं नाम चतुर्थः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।